श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुमलाहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रयतुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणामेव निपुणम् हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणावीभूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि जडानां चैतन्यस्तमकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुमलाहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रयतुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणामेव निपुणम् हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणावीभूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि जडानां चैतन्यस्तमकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुमलाहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रयतुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये